ओम हरि ओम ओम गणानान्त्वां गणपतिं भवामहे कविं कवीनामुपमश्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोतिभिश्चेदसाधनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीपते नीनामस्त्रियवरोम् गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। श्रीमन्महागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ देवीं वाजयन्तदेवास्तां विश्वरूपावतो वदन्ते सानो विशेषमोद्यन्त्वादे गुर्वारस्मानुसुदेतोम् अयं मुहूर्तस्तु मुहूर्तोऽस्तु एतत्सुमुहूर्तकाले सूर्यादीनां भवानां ग्रहाणाम् अत्यन्तम् आनुकूल्यतावसिद्धिरस्तु। हरिः ओम्। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलायां त्रयोस्मिन् त्वरणात् पुंसां तपो निर्मङ्गलम् शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तोपास्महे। लाभस्तेषां जयस्तेषां